लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। सम्पूर्णलोकेषु सुन्दर रघुवंशनायक करुणाकर निधानानां श्रीरामस्य चरणकमलपादौ भवद्भ्यः सर्वेभ्यः कल्याणप्रदौ भवताम्। प्रियाः रामानन्दयुताः श्रोतारः, अहं निधिः तिवारी समेषां भवतां मङ्गलकामनाः कामये। श्रोतारः, कार्यक्रमस्यारम्भे भवन्तः सुभाषितप्रभागं शृण्वन्तु। अनुभागोऽयं प्रस्तूयते सहयोगिनया मम निधिना। सत्यस्य वचनं श्रेयः सत्यादपि हितं वदेत् यद्भूतहितमत्यन्तम् एतत् सत्यमतं मम। यद्यपि सत्य वचन बोलना श्रेयस्कर है, तथापि उस सत्य को ही बोलना चाहिए जिससे सर्वजन का कल्याण हो। श्लोककर्ता नारद के विचार से तो जो बात सभी का कल्याण करती है वही सत्य है। साधुक्तं भवत्या। संगीतानुरागिणः मे प्रियाः श्रोतृवृन्दाः, एतस्य कार्यक्रमस्य प्रसंगानुभागः भवन्तः सर्वे अधुना श्रोष्यन्ति। नरेन्द्र दत्त सीमवालेन गीतमेकम्। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् देव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। प्रातर्नमामि महिषा सुरचण्डमुण्डा शुम्भासुरप्रमुखदैत्यविनाशदक्षाम् ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलाम् चण्डीं समस्तसुरमूर्तिमनेकरूपाम्। प्रभागाय एतस्मै धन्यवादाः भवति। श्रोतारः, जिज्ञासा मानवस्य प्रवृत्तिः वर्तते, येन कारणेन नवीनाविष्काराः प्रकाशे आयान्ति। जिज्ञासा शान्तये मनुष्याः देशविदेशौ प्रत्यपि ज्ञानसंवर्धने उत्सुकाः भवन्ति। देशविदेशयोः घटनाम् आधृत्य साप्ताहिकी वार्तायाः प्रमुखवार्ताः कथयति मम समकक्षिणी सुषमा शर्मा। राष्ट्रिय युवा दिवसोपलक्ष्ये राष्ट्रपतिना युवा प्रकरणानां मन्त्रिणा अनुराग ठाकुरेण स्वामी विवेकानन्द जयन्त्योपलक्ष्ये तेभ्यः श्रद्धाञ्जलिः समर्पिता। महाराष्ट्रे प्रधानमन्त्रिणा नरेन्द्र मोदिना 63,500 कोट्यधिक रूप्यकाणां बहवः विकास परियोजनाः शुभारम्भिताः। वाणिज्यिक जलपोतेषु नैजेन्तर्येण आक्रमणानां प्रत्युत्तरे अमेरिका ब्रिटेन देशयोः हौसी विद्रोहिणः विरुध्य विस्तृतरूपेण वायु आक्रमणानि प्रारब्धानि। उत्तर भारतदेशः शीतलहर्याः प्रकोपे वर्तते। बहवः प्रदेशाः गहन कुज्झटिकायाः कारणात् आच्छादिताः सन्ति।
मोहाली त्रिदिवसीय क्रिकेट श्रृंखलायाः प्रथम 20-20 प्रतिस्पर्धायां भारतदेशेन अफगानिस्तानदेशं 6 धावनाङ्कैः पराभूतम्। राम मन्दिर प्राण प्रतिष्ठायाः आहत्य 11 दिवसानां विशेष अनुष्ठानं प्रारब्धम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना सम्प्रसारितः श्रव्य सन्देशः एकः। धन्यवादाः भवत्यै। मे संस्कृत समुपासकाः श्रोतारः, भवन्तः यथा जानन्ति यत् ज्ञानप्रवाहे संवर्धने च गुरूणाम् उपदेशः दीपकस्य समानमेव प्रकाशयति अस्मान्। कार्यक्रमस्यास्य उपक्रमे अपि भवतां सकल ज्ञान संवर्धनाय उपस्थिताः वर्तन्ते श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य शिक्षाशास्त्र विभागस्य सहायकाचार्यः डॉक्टर शिवदत्त आर्य महोदयाः। तैः सह वार्तां साधयति पुनीत त्रिपाठी। प्रियाः श्रोतारः, अद्य अस्माभिः सह आकाशवाण्यां समुपस्थिताः सन्ति श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य शिक्षाशास्त्र विभागस्य सहायकाचार्यः डॉक्टर शिवदत्त आर्य महोदयः। नमस्काराः महोदयाय। नमस्कारः। सुस्वागतम् अस्ति अत्र भवताम् आकाशवाण्याः संस्कृत साप्ताहिकीति कार्यक्रमस्यान्तर्गतस्य ज्ञान विज्ञान साक्षात्कार प्रभागे। धन्यवाद महोदय। महोदय, भवान् शिक्षाशास्त्रज्ञो विद्यते, एवं तावत् अध्यापक शिक्षायां मूल्यानाम् उपादेयता भवता का दृष्टा उत वा प्रकल्पिता, कथयन्तु कृपया भवान्। महोदय, उत्तमः प्रश्नः वर्तते। वर्तमान सन्दर्भे वयं जानन्ति यत् अस्माकं समाजे राष्ट्रे नागरिकाणां निर्माणे मुख्यतया अध्यापकानां भूमिका वर्तते। ते अध्यापकाः यदि मूल्ययुक्ताः भविष्यन्ति तदा अस्माकं ये नागरिकाः सन्ति ते सम्यक् रीत्या स्वजीवनस्य विकासं कर्तुं शक्यन्ते। तदनन्तरं ते यदा स्वविकासं सम्यक् रीत्या कर्तुं शक्यन्ते ते राष्ट्रनिर्माणे समाजविकासाय च स्वयोगदानं सम्यक्तया दातुं शक्नुवन्ति। एतदर्थं ये शिक्षकाः सन्ति तेषु विविधमूल्यानां प्रत्यक्षीकरणम् आवश्यकम् अस्ति व्यवहारे। यथा एकं मूल्यं वर्तते कर्तव्यपरायणता। कर्तव्यपरायणे यदि शिक्षकः स्वकर्तव्यनिर्धारणे यत् किमपि कर्तव्यनिर्धारणं वर्तते तत् सम्यक् रूपं कार्यं करोति, तदनन्तरम् अस्माकं ये अधिकं कर्तारः सन्ति ते सम्यक् रीत्या अवगमनं कर्तुं शक्नुवन्ति। तदर्थं मूल्यानां विकासः बहु आवश्यकं वर्तते, परञ्च मूल्यानां विकासस्य शिक्षा यदि कस्मै दास्यामः तदा स्वयमेव ते मूल्याः स्वजीवने भविष्यामः। एतदर्थं ये अध्यापकाः सन्ति यथा एकं स्वशिक्षणे अभिवादनं वर्तते। अभिवादनमपि एकं बहु आवश्यकं मूल्यं वर्तते, परन्तु वर्तमान समये तत् छात्रेषु न दृश्यते। तत् व्यवहाररूपे ते कृत्वा अवगमनं कर्तुं शक्नुवन्ति यत् अभिवादनेन को लाभः। एकः श्लोकः वर्तते, अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। तो अभिवादनेन को लाभः भवितुं शक्यन्ते भवता। एतदर्थम् अभिवादनम् अवश्यमेव करणीयम्। अनन्तरं दया, क्षमा, अहिंसा, सत्य, धैर्य, संयम इत्यादिके ये मूल्याः सन्ति। एतस्य एकम् उदाहरणं तस्मै छात्राणां सम्मुखे अवश्यमेव प्रस्तुतीकरणं कर्तुं शक्यते। एतदर्थं शिक्षा प्रक्रियायाम् अध्यापक शिक्षा प्रक्रियायां सैद्धान्तिक रूपेण प्रायोगिक रूपेण विविधाः कार्यक्रमाः सन्ति। तेषां ये भविष्ये ये अध्यापकाः भविष्यन्ति ते शिक्षणे प्रशिक्षणे एतद् ज्ञानं कुर्वन्ति, तथा च मूल्ययुक्ता शिक्षा कथं छात्राणां दातुं शक्यन्ते एतस्मिन् विषये ते स्वनिर्माणमपि कुर्वन्ति। तथा च अस्माकं या आवश्यकता वर्तते समाजे राष्ट्रे तादृश निर्माणार्थं ते प्रयासः अपि कुर्वन्ति। अस्मिन् सन्दर्भे वर्तमान समये तकनीकी अपि उपयोगः ते कर्तुं शक्नुवन्ति। यथा सूचनानां सम्यक् रीत्या ते प्रापणानन्तरं ते छात्राणामपि सद्यः किमपि कोऽपि परिवर्तनं वर्तते, कोऽपि नूतनं ज्ञानं वर्तते ते दातुं शक्नुवन्ति। एतदर्थम् अध्यापक शिक्षायां
मूल्यानां बहु आवश्यकता वर्तते, परं च मूल्यानां विकासाय सतत प्रयासस्य आवश्यकता वर्तते। सतत प्रयासेनैव छात्राणां सम्यक्रीत्या विकासः भविष्यति। शोभनम् आचार्य, भवता योगदर्शनस्योपरि अध्ययनं विभिन्नासु कार्यशालासु भवता योगदर्शनम् आलक्ष्य अनेकानि शोधपत्राणि स्वीयानुभवाश्च प्रकटितानि। तर्हि चिन्तायुते शरीरे अथवा सुस्थिर जीवनशैली योगस्य शिक्षायाः किम् उपादेयत्? अस्माकं श्रोतृजनान् कृपया। योग शिक्षा वर्तमान संदर्भे चिन्तायुते शरीरे बहु आवश्यकं वर्तते। जना सुखमय जीवनस्य इच्छा कुर्वन्ति, कल्पना एतदर्थं ते कथं ते सुखमय जीवनं कर्तुं शक्नुवन्ति एतस्य अस्मिन् मूले योग शिक्षा बहु सहायकं भवितुं शक्यते। एका सुस्थिर जीवनशैली मुख्यतया सुखमय जीवनशैली एतद् वयं ज्ञातुं शक्नुमः। एतदर्थं योग शिक्षा भवन्तः सर्वे जानन्ति एव इदानीं यत् योग माध्यमेन यथा तत्र प्रथमः महर्षि पतञ्जलिना उक्तं यत् योगश्चित्तवृत्ति निरोधः। सर्वं तत्र चित्तेषु वर्तते। यत्किमपि मनसि भवति यदि स कर्मणापि जायते तदा तस्य विकासः दृश्यते, तस्य जीवनस्य व्यवहारात् दृश्यते। एतदर्थं तत्र ये अङ्गानि सन्ति यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधि इत्यनेन अष्टेषु अङ्गेषु यथा यम नियम तत्र प्राणायाम ध्यान एतद् बहु मुख्यं वर्तते। तद् योग शिक्षा माध्यमेन तत्र यत् सैद्धान्तिक रूपेण अस्ति सा यदि प्रायोगिक रूपेण आगमिष्यन्ति जीवनेषु तदा बहु सम्यक् रीत्या जीवनस्य विकासः भवितुं शक्यते। यथा सामान्य रूपेण ध्यानम् अस्ति, ध्यानं स्वप्रयासेन ते ज्ञातुं शक्नुवन्ति। ध्यान कुत्रापि यदि भवितुं मनस्य स्थिरीकरणार्थं ध्यानस्य बहु आवश्यकं वर्तते। ध्यानेन यदि प्रातः काले वयम् उत्थाय महत् कार्यं करिष्यन्ति तदा तस्मिन् मूले ध्यानमपि बहु आवश्यकं वर्तते। एतदर्थं योग शिक्षा बहु आवश्यकं वर्तते। योगेषु ये आसनानि सन्ति, आसनानां यथा सूर्यनमस्कारेण मुख्यतया पूर्ण शारीरिक आङ्गिक क्रिया जायते। तो अत्र जीवन विकासाय केवलं शरीरस्य विकासस्य आवश्यकता न वर्तते, तत्र मनसि यत्किमपि चलति एकाग्रचित्तरूपा यत् कार्यं यदि भविष्यति तदा तत् कार्यं सफलमपि जायते। तो वर्तमान समय एकः शब्दः वर्तते आङ्ग्लभाषायां सस्टेनेबल डेवलपमेंट। सुस्थिर विकासः यत् भवति अस्माकं किञ्चित् हानिः अपि न जायते तथा च अन्ये अपि हानिः न जायते। एतदर्थं प्रयासः यदि योगेन माध्यमेन भविष्यति। योगः किं करोति? योगः कस्यापि हानिः न करोति, स्वविकासेन सह अन्येऽपि विकासस्य कृते मार्गः प्रशस्त करोति। एतदर्थं योग शिक्षा तत्र प्राथमिक स्तरतः उच्च स्तर पर्यन्तं बहु आवश्यकं वर्तते और एतस्य प्रयोगः अपि सर्वत्र प्रचलति। तत्र प्रायोगिकदृष्ट्या तत्र योग शिक्षा ये शिक्षकाः सन्ति ते सामान्यरूपेण विद्यालय प्रारम्भे अथवा कक्षा प्रारम्भे ते तत्र योगस्य अभ्यासः अपि कुर्वन्ति। एतेषु योग शिक्षकाणां भूमिका अपि बहु आवश्यकं वर्तते। योग शिक्षा सम्बन्धी यद् ज्ञानम् अस्ति तत् ज्ञानं मुख्यतया भारते पूर्वमेव आसीत्, परं च अत्र अस्माकं प्रधानमन्त्रिणः प्रयासेन तत्र बहु व्यापकरूपेण भारतवर्षे अथवा विश्वे प्रचलति। महोदय, भवता साक्षात्काराय स्वीय बहुमूल्य समयः प्रदत्तः, एतदर्थं भवते वचांसि समर्पयामि। धन्यवादः। धन्यवादाः महाभागेभ्यः। श्रोतारः शृण्वन्तु, साम्प्रतं संस्कृत जगता सम्बद्धः संस्कृत दिग्दर्शन उपक्रमः अस्य कार्यक्रमस्य यः प्रस्तूयते पुरुषोत्तम शर्मणा। शुक्रवासरे जनवरी मासस्य 12 दिनाङ्के राष्ट्रिय युव दिवसस्य अवसरे केन्द्रीय संस्कृत विश्वविद्यालये स्वामिनः विवेकानन्दस्य जयन्ती आमानिता। अत्रावसरे विश्वविद्यालयस्य कुलपतिना उक्तं यत् युवभिः स्वामिनः विवेकानन्दस्य आदर्शानाम् अनुकरणं कर्तव्यम्। श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये गुरुवासरे पूर्व प्रधानमन्त्रिणः श्री लाल बहादुर शास्त्रिणः पुण्यतिथिः आमानिता। अत्रावसरे विश्वविद्यालयस्य कुलपतिना शिक्षकैः छात्रैश्च शास्त्रीवर्याय श्रद्धाञ्जलिः समर्पिता।
धन्यवादाः भवते। श्रोतृवृन्दाः सम्प्रति उपक्रमो आगतः बालवल्लरी इत्याख्यस्य प्रभागस्य। एनं प्रभागं बालानां मोदनाय मनोरञ्जनाय च प्रस्तौति मम सहयोगिनी साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति चतुरः वृद्धः। एकः वृद्धः आसीत्। सः अतीव क्षुधापीडितः आसीत्। मार्गे गच्छन् एकः आम्रवृक्षः वने आसीत्। वृद्धः आम्रवृक्षस्य समीपम् अगच्छत्। वृक्षे बहूनि फलानि आसन्, अपि च वानराः आसन्। वृद्धः अचिन्तयत्, अहं वृद्धः अस्मि, मम शरीरे शक्तिः नास्ति। वृक्षः उन्नतः अस्ति, कथम् उपरि गच्छामि, कथं च फलं प्राप्नोमि, अपि च वानराः सन्ति। वृद्धः एकम् उपायम् अकरोत्। वृद्धः अकूर्दत। वानराः अपि तेन सह कूर्दमानाः आसन्। तदनन्तरं वृद्धः एकं पाषाणखण्डं स्वीकृत्य औक्षिपत्। वानराः अपि फलानि औक्षिपन्। इदानीं वृद्धः तानि फलानि स्वीकृत्य सन्तोषेण अखादत्। अत एव उच्यते, असमर्थता तु शरीरे एव भवितुमर्हति, किन्तु बुद्धौ न। धन्यवादाः भवत्यै। श्रोतारः, अस्माकं संविधाने उल्लिखितानां भाषाणाम् अस्मान् सूत्रेण बध्नाति। एक भारतं श्रेष्ठ भारतम् इत्यस्मिन् उपक्रमे अपि विभिन्नासु भाषासु वाक्यानि कथयति मम सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति, महाकवि कालिदासः न केवलं भारतस्य प्रत्युत विश्वस्य श्रेष्ठ कविः अस्ति। पहला वाक्य है, महाकवि कालिदास न केवल भारत के अपितु विश्व के श्रेष्ठ कवि हैं। मगही में महाकवि कालिदास न केवल भारत के अपितु विश्व के श्रेष्ठ कवि हल्थिन्। द्वितीयं वाक्यमस्ति, महाकवि कालिदासस्य प्रतिभा सर्वतोमुखी अस्ति। दूसरा वाक्य है, महाकवि कालिदास की प्रतिभा सर्वतोमुखी है। मगही में महाकवि कालिदास के प्रतिभा सर्वतोमुखी हलै। तृतीयं वाक्यमस्ति, संस्कृत साहित्ये अयं महाकविः अद्वितीय स्थानं धारयति। तीसरा वाक्य है, संस्कृत साहित्य में महाकवि कालिदास का अद्वितीय स्थान है। मगही में संस्कृत साहित्य में महाकवि कालिदास के अद्वितीय स्थान है। चतुर्थं वाक्यमस्ति, महाकविः कालिदासः कविकुलगुरुः इति कथ्यते। चौथा वाक्य है, महाकवि कालिदास को कवि कुलगुरु कहा जाता है। मगही में महाकवि कालिदास के कवि कुलगुरु कहल जा है। पंचमं वाक्यमस्ति, विश्व साहित्ये कालिदासस्य तुलना शेक्सपियर इत्यनेन सह भवति। पांचवा वाक्य है, विश्व साहित्य में कालिदास की तुलना शेक्सपियर के साथ होती है। मगही में विश्व साहित्य में कालिदास के तुलना शेक्सपियर के साथ होव है। धन्यवादाः। साधुवादाः भवत्यै। प्रियाः बान्धवाः, सम्प्रति समागतः अवसानकालः। भवतां समेषां कार्यक्रमम् आलक्ष्य निर्देशनानि टिप्पण्यः च अस्मान् प्रेरयन्ति सर्वदा। भवन्तः सर्वे sanskritsaaptahiki@gmail.com इत्यत्र स्वीय विचारान् कथयन् प्रेरयन्तु अस्मान्। तावत्पर्यन्तम् शुभं मंगलम्। नमो नमः।